Question 12. रामस्य राज्याभिषेकसमये सीता आञ्जनेयाय किं दत्तवती? ए. रामस्य राज्याभिषेकसमये सीता तस्मै एकं पुष्पं दत्तवती। बी. रामस्य राज्याभिषेकसमये सीता आञ्जनेयाय एकम् अङ्गुलीयकं रिङ्ग् दत्तवती। सी. सा राज्याभिषेकसमये आञ्जनेयाय एकं कण्ठहारं दत्तवती। डी. रामस्य राज्याभिषेकसमये सीता आञ्जनेयाय किमपि न दत्तवती।